अकारिकञ्जिष्णोरस्वस्य पालिनः सुरभिनो मुखाकारत प्राण आयुगुंहितारिखता दधिस्नानं समर्पयामि दधिस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि शुद्धाङ्गाचमनीयं जलं समर्पयामि ॐ मा पञ्चनद्यः सरस्वतीमपि अन्ति स्रोतयः सरस्वती तु पञ्चधासो देशे भवत्सरिता पंचामृतं मया नीतं पयोदधिकृतं मधुतरकरा समायुक्तं स्नानार्हं प्रतिगृहीतां भगवते गंगा केशवाय नमो नमः। ॐ मा घृतं विविक्षे घृतावश्यजोर्घृते श्रितो घृतावश्यधाम अल्पमधामा वहमा दयस्व स्वाहा व्रतं प्रकवक्षिहव्यात्मा घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि शुद्धाङ्गाचमनीयं जलं समर्पयामि भगवते गंगा केशवाय नमो नमः। पयः पृथिव्यां पय औषधि पयो दिव्यान्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सान्तुमजमा भगवते गंगा केशवाय नमो नमः। पयास्नानं समर्पयामि पयास्नानान्ते शुद्धोदकजलस्नानं समर्पयामि शुद्धाङ्गाचमनीयं जलं समर्पयामि वेन्द्रे धानिदधे पदं मा समूढमशपाकुशुरेश्वाहा ॐ मा सहस्रशीलिका पुरुकः सहस्राक्षः सहस्रपाकाशभूर्विगुं सर्वतः स्मृत्वा चतितदसाङ्गुलां मा पुरुष एवेदगो सर्वञ्जभूतञ्जभाव्यां मा उतामृतदस्ये सानो जदन्ये नातिरोहति एतावार्ष्य महिमातो जायांश पूरुकः पादोष विश्वाभूता त्रिपादश्यामृतं दिवे त्रिपादूर्ध्वौदय पुरुषः पादोषेह भवत् पुनः ततो विक्वं विक्राम शासनानशने अभि ततो विराड जायत विराजो अधिपूर्वकः स जातो अत्यर्च तपस्या भूमिमदो पुरः तस्मात् न्यासर्वभूतः शामृतं मृगदाज्यं मा पशु साञ्चग्रे वायुव्यानारण्या ग्राम्यश्च तस्मान्न्यासर्वभूतरिचः सामान्यजन्दिरे छन्दाकुशीनिरे तस्मात् जायता तस्मात् स्वा अजायन्त नेके चोभयादतः गावोहनिरे तस्मात् जाता अजावयः तञ्जन्यं परहिकप्रोक्षं मुरुगं जातमूर्तः तेन देवा अयजन्त साध्यारिभयसेत् पूर्वं यददुः कदिधा व्यकल्पयन्ना दुःखं किमस्यासीत् किं बाहु किमूरुपादाच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तस्य तद्वैश्यः पद्व्याङ्गुशूत्रो वजायता चन्द्रमा मनशो जातवृक्षोः सूर्यो वजायता श्रोत्राद्वायुष प्राणच मुखादग्निरजायता नाभ्या आसे दन्तरिक्षगो शेषणोर्योः समवर्तता पृथिव्यां भूमृदिशः श्रोत्रां तथा लोकान् कल्पयन्नायत पुरुकेण हविखा देवा यज्ञमतन्वता वसन्तोऽस्यासीत् राज्यं ग्रीक्मैत्महासरध्वभिः सप्तास्यासन् पर्धस्त्रिः सप्तसमितः कृताः देवा यज्ञं तन्नवानाम् आवतरन् पुरुकां पशुं मायन्ते नग्नमयजन्त देवास्तान् धर्माणि कृतमान्या षण्णाते हनाकं महिमानः सजन्ते पूर्वे साध्याः शान्तिदेवाः सुवर्णरथसजां चन्द्रामृण्मयीं लक्ष्मीं जातवेदोम् आवाहताम् आवाह जातवेदो लक्ष्मीं नभगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषारः अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदनीं श्रियं देव भवये शीर्मा देवी जुषतां कांशोष्मितावृण्य प्राकारां मात्रां ज्वलन्तीं प्रपदां तर्पयन्तीं पद्मे स्थितां पद्मृणां तामि होपापये श्रियं चन्द्रां प्रभासां यसा ज्वलन्तीं श्रियं लोके देवजुष्टावतारां तां पद्मीं श्रवणं प्रपद्ये लक्ष्मीर्मेरस्तां ताम्रणे आदित्यवर्णे तपसोदयातो वनस्पतिस्तविक्षोदविल्वा तस्य फलान् प्रपदारदन्तु मायन्तरायाश्च बाह्या लक्ष्मी उपैतुमा देवसखा कीर्तिश्यामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिविद्धिं ददातु मे शुक्तिमासां फलान् ज्येष्ठां लक्ष्मीना सयाम्यहम् अभूतिं च वृद्धिं च शर्वाण्यरुमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशणे ईश्वरे प्रभूतानां तामि होपक्वै श्रियं मनुषः काममाकृतिं वाचा सत्यमसीमहे पशूनां रूपन्यस्यामि श्रीश्रेतांशः कर्तव्येन प्रजा भूतामैषं भवकर्तमा श्रियं वासै मे गुणे मातरं पद्ममालिनीम् आभाषेन्द्रसिद्धानि जिगणितवशमेग्महे निजदेवी मातरं श्रियं वासै मे गुणे आद्रां मुदकर्णीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदोम् आवह आद्रामि हकर्णीं यष्टिं सुवर्णां हेममालिनीं शौर्यां मृण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवाह जातवेदो लक्ष्मीं नभगामिनीं यस्यां मृण्यं प्रभूतं गापोदाशोषान् विन्देयं पुरुषानः ध्यासुरी प्रतो भूत्वा जुयादाजमनभांशु श्रियं पञ्चदशं चास्त्रैकामः सप्तं जपेत् श्रीधानि दधे पदं मा शमूढवस्य वाकुशुरे स्वाहा
भगवते गंगाकेशवाय नमो नमः ध्यायेध्यानं समर्पयामि कृष्णानिहं जलम् ॐ माते वशित्वा सवितुः व्रजवेश्विनोर्बाहुभ्यां पूषणो हस्ताभ्यां मा वाद्योः वाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि क्रियातन्त्रवादिष्टानिहं जलं समर्पयामि भगवते गंगाकेशवाय नमो नमः ॐ मार्जाः फलनिर्जा अफला अपुपाजा चक्मिणीः बृहस्पति प्रसोस्तास्तानो मुञ्चन्त्वगुंहसः भगवते गंगाकेशवाय नमो नमः फलोदक्षिणानं समर्पयामि फलोदक्षिणानान्ते शुद्धोदकजलस्नानं समर्पयामि शुद्धाङ्गात्मनीयं जलं समर्पयामि आगुरसमुद्भय सर्गोषूर्जे शन्तकोशमाहितम् अपागुरस्य जोरसस्तम्भो गृह्णाममुक्तयामग्रहीतो चन्द्रायित्वा दुष्टं गृह्णामेकतेजो निरिन्दरायित्वा दुष्टतमं मात् भगवते गंगाकेशवाय नमो नमः सकलकलास्नानं समर्पयामि सकलकलास्नानान्ते शुद्धोदकजलस्नानं समर्पयामि शुद्धाङ्गात्मनीयं जलं समर्पयामि नैवेद्यं निवेदयामि निवेद्यान्ते आत्मनीयं जलं सर्वयामि प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा मध्ये मध्ये पानीयम् आचमनीयं जलं समर्पयामि ऋतुकालोद्भव फलं समर्पयामि ओम त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये देहान् सुमुखो भूत्वा प्रसीद परमेश्वरः।